अथ 20अधिकशततमः सर्गः। प्रतिप्रयाते काकुत्स्थे महेन्द्रः पाकशासनः। अब्रवीत् परमप्रीतो राघवम् प्राञ्जलिम् स्थितम्। अमोघम् दर्शनम् राम तवास्माकम् नरर्षभ। प्रीतियुक्ता स्म तेन त्वम् ब्रूहि यन्मनसेप्सितम्। एवमुक्तो महेन्द्रेण प्रसन्नेन महात्मना। सुप्रसन्नमना हृष्टो वचनम् प्राह राघवः। यदि प्रीतिः समुत्पन्ना मयि ते विबुधेश्वर। वक्ष्यामि कुरु मे सत्यम् वचनम् वदताम् वर। मम हेतोः पराक्रान्ता ये गतायमसादनम्। ते सर्वे जीवितम् प्राप्य समुत्तिष्ठन्तु वानराः। मत्कृते विप्रयुक्ता ये पुत्रैर्दारैश्च वानराः। तान् प्रीतमनसः सर्वान् द्रष्टुमिच्छामि मानद। विक्रान्ताश्चापि शूराश्च न मृत्युम् गणयन्ति च। कृतयत्ना विपन्नाश्च जीवयैतान् पुरन्दर। मत्प्रियेष्वभिरक्ताश्च न मृत्युम् गणयन्ति ये। त्वत्प्रसादात् समेयुस्ते वरमेतमहम् वृणे। नीरुजो निर्वृणांश्चैव सम्पन्नबलपौरुषान्। गोलाङ्गूलांस्तथर्क्षांश्च द्रष्टुमिच्छामि मानद। अकाले चापि पुष्पाणि मूलानि च फलानि च। नद्यश्च विमलास्तत्र तिष्ठेयुर्यत्र वानराः। श्रुत्वा तु वचनम् तस्य राघवस्य महात्मनः। महेन्द्रः प्रत्युवाचेदम् वचनम् प्रीतिसंयुतम्। महानयम् वरस्तातयस्त्वयोक्तो रघूत्तमा। गिर्मयानोक्तपूर्वम् च तस्मादेतद्भविष्यति। समुत्तिष्ठन्तु ते सर्वे हता ये युधि राक्षसैः। वृक्षाश्च सह गोपुच्छैर्निकृत्ताननबाहवः। नीरुजो निर्व्रणाश्चैव सम्पन्नबलपौरुषाः। समुत्थास्यन्ति हरयः सुप्ता निद्राक्षये यथा। सुहृद्भिर्बान्धवैश्चैव ज्ञातिभिः स्वजनेन च। सर्व एव समेष्यन्ति संयुक्ताः परया मुदा। अकाले पुष्पशबलाः फलवन्तश्च पादपाः। भविष्यन्ति महेश्वास नद्यश्च सलिलायुताः। सव्रणैः प्रथमम् गात्रैरिदानीम् निर्व्रणैः समैः। ततः समुत्थिताः सर्वे सुप्त्वेव हरिसत्तमाः। बभूवुर्वानराः सर्वे किम् त्वेतदिति विस्मिताः। काकुत्स्थम् परिपूर्णार्थम् दृष्ट्वा सर्वे सुरोत्तमाः। अब्रुवन् परमप्रीताः स्तुत्वा रामम् सलक्ष्मणम्। गच्छायोध्यामितो राजन् विसर्जय च वानरान्। मैथिलीम् सान्त्वयस्वैनामनुरक्ताम् यशस्विनीम्। भ्रातरम् भरतम् पश्य त्वच्छोकाद्व्रतचारिणम्। शत्रुघ्नम् च महात्मानम् मातृः सर्वाः परन्तप। अभिषेचय चात्मानम् पौरान् गत्वा प्रहर्षय। एवमुक्त्वा सहस्राक्षो रामम् सौमित्रिणा सह। विमानैः सूर्यसङ्काशैर्ययौ हृष्टः सुरैः सह। अभिवाद्य च काकुत्स्थः सर्वांस्तांस्त्रिदशोत्तमान्। लक्ष्मणेन सह भ्रात्रा वासमाज्ञापयत्तदा। ततस्तु सा लक्ष्मण रामपालिता महाचमूरहृष्टजना यशस्विनी। श्रिया ज्वलन्ती विरराज सर्वतो निशा प्रणीते वहि शीतरश्मिना। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 20अधिकशततमः सर्गः।